अथ विष्णु सूक्तम् ओम विष्णुर्मुखं वीर्याणि प्रवोचं यः पार्थिवानि विमहे रजागं धियोऽस्कभायदुत्तरगम् तथस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमधि विष्णोः पृष्टमधि विष्णोश्नप्त्रेस्थो विष्णोस्योरति विष्णोर्ध्रुवमधि वैष्णवमधि विष्णवे त्वा तदस्य प्रियमभिपाथोऽस्याम् नरो यत्र देवयवो मदन्ति पुरक्रमस्य स हि बन्धुरित्थात् विष्णोः पदे परमे मध्वोत्सह प्रतद्विष्णोस्तव दे वीर्याय भृगो न भीमः कुचरो गिरिष्ठा यस्योरुषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा हरो मात्रया तनुवावृधान न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेषयेताम् क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासोऽस्य कीरयो जनातः पूरुक्षितिगं सुजनिमाचकार सिद्धेव पृथिवीमेषयेताम् विचक्रमे चतर्चतं महित्वा प्रविष्णुरस्तु तव धस्तवेयान् देशग्रह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यतयतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगं तदा पश्यन्ति सूरयः दिवेव चक्षुरातम् तद्विप्रातो विपण्यवो जागृवागम् तत्समिन्धते विष्णोर्यत्परमम् पदम् पर्याप्यानन्तरायाय सर्वस्तोमोदिरात्रोत्तममगर्भवति सर्वस्याप्यै सर्वस्य दित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ शान्तिः शान्तिः शान्तिः।